इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका ऋचा झा। आदौ मुख्य वार्ताः। भारत बायोटेक इत्युपक्रमाय द्विवर्षीयात् अष्टादश वयो वर्गीयेभ्यः बालकेभ्यः कोविड सूच्यौषध प्रदानाय सूच्यौषधस्य द्वितीय तृतीय चरणात्मकाय परीक्षणाय अनुमति संजाता। राष्ट्रीय प्रविधि परामर्शदात्री समूहेन कोविशील्ड इति सूच्यौषधस्य द्वयोः सूच्यौषधयोः मध्ये अन्तरालावधिः द्वादश सप्ताहात् षोडश सप्ताह पर्यन्तं करणार्थं परामर्शः प्रदत्तः। देशे साम्प्रतं यावत् द्विसप्तति लक्षाधिक सप्तदश कोटि मितानि सूच्यौषधानि जनेभ्यः प्रदत्तानि। स्वस्थतामितिः द्विषड् दशमलवोत्तर त्र्यशीति प्रतिशन्मिता संजाता। कोविड संक्रमणेषु अपचेतिं निध्याय दिल्ल्यां प्राणवायु आवश्यकतायामपि न्यूनता समागता। अपि च मध्यप्रदेशे बिहारे च कोविड संक्रमण प्रकरणेषु नैयून्यस्य संकेतानि सम्प्राप्तानि। प्रियाः श्रोतारः, समस्ते अपि देशे पुनः समेधमानेन विकराल कोरोना संक्रमणेन जनसामान्याः भयाकुलाः दरीदृश्यन्ते। अतः भवन्तः प्रार्थयन्ते यत् सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, असावधानता नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयं नूनमेव परिपालयन्तु। मुखावरकं सन्धारयन्तु, दैहिकदौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि समवधानता अपि। अथ वार्ताः विस्तरेण। भारते कोविड प्रतिरोधी सूच्यौषधाभियानं जवीयस्या गत्या प्रवर्तते। देशे साम्प्रतं यावत् द्विसप्तति लक्षाधिक सप्तदश कोटि मितानि सूच्यौषधानि जनेभ्यः वितरितानि सन्ति। केन्द्रीय स्वास्थ्य मन्त्रालयेन विज्ञापितं यत् विगतासु चतुर्विंशति होरासु चतुर्णवति सहस्राधिक अष्टादश लक्ष जनाः कोरोना सूच्यौषधानि प्राप्नुवन्तः। एतदन्तरा देशे विगते दिने द्विषष्टि सहस्राधिक त्रिलक्ष मितानि नूतनानि कोरोना संक्रमण प्रकरणानि प्राप्तानि। साम्प्रतं यावत् देशे सप्तत्रिंशल्लक्षाधिक द्विकोटि जनाः कोरोना महामार्याः संक्रमिताः अभूवन्। स्वास्थ्य मन्त्रालयानुसारि विगते नक्तन्दिने चतुःसहस्राधिकाः जनाः कोरोना संक्रमणेन मृत्युमुपगताः सन्ति। एतत् समेत्य देशे साम्प्रतं यावत् कोविडतः मृत्युमुपगतानां संख्या अष्टपञ्चाशत् सहस्राधिक द्विलक्षमिता संजाता। एतदतिरिच्य ह्यः देशे त्रिलक्षाधिक जनाः कोरोना संक्रमण मुक्ताः अभूवन्। मन्त्रालयेन संसूचितं यत् कोविडतः स्वस्थताम् अवाप्तवतां संख्या सप्तनवति लक्षाधिक एककोटि मिता अभूत्। वर्तमान देशे दश सहस्राधिक सप्तत्रिंशल्लक्ष जनाः उपचाराधीनाः सन्ति। भारतीयायुर्विज्ञान परिषदनुगुणं विगते अहोरात्रे देशे चतुष्षष्टि सहस्राधिक अष्टादश लक्ष मितानि कोरोना परीक्षणानि संजातानि। प्रधानमन्त्रिणा नरेन्द्रमोदिना देशे प्राणवायु आपूर्तिं सममेव औषधापूर्तिमभिलक्ष्य विगते दिवसे समायोजितस्य उच्चस्तरीय समीक्षोपवेशनस्य अध्यक्षता विहिता। अस्मिन् उपवेशने कोविड सम्बद्धानां औषधीनां उपकरणानां च विषये विस्तरेण चर्चा समनुष्ठिता। विभिन्नै केन्द्रीय मन्त्रिभिः प्रधानमन्त्रिणं विज्ञापितं यत् उत्पादन संवर्धनाय सममेव आवश्यक साहाय्योपलब्धतायै निर्मातारः प्रतिदिनं चर्चारताः सन्ति। आवश्यक औषधीनाम् उत्पादनस्य भण्डारस्य विषये उपवेशनेऽस्मिन् अधिकारिभिः प्रधानमन्त्रिणं प्रति विस्तरेण सूचना प्रदत्ता। रेमडेसिविर सहितानां समेषाम् औषधीनां विगतेषु दिवसेषु उत्पादनं संवर्धितम् इत्यपि संसूचितम्। प्रधानमन्त्रिणा देशे प्राणवायु उपलब्धताम् आपूर्ति स्थितिम् अभिलक्ष्य अपि चर्चा समनुष्ठिता। प्रधानमन्त्रिणा नरेन्द्रमोदिना भणितं यत् राज्यानि समयबद्धरूपेण प्राणवायु औषधीन् अभिलक्ष्य सम्यक् रूपेण वितरणं निरीक्षणं च कुर्युः इति।
इदं संस्कृत वार्ता प्रसारणम् आकाशवाणीतः प्रसार्यते। दैशिकी वैदेशिकीश्च प्रत्यग्रवार्ताः ज्ञातुं नुदन्तु न्यूज ऑन एआईआर इति अस्माकम् अन्तर्जालीय वेब फलकम्। भारते कोविड संक्रमणस्य द्वितीय तरंग मध्ये बालकेभ्यः सुखावह सूचना। भारत बायोटेक इत्युपक्रमेण द्विवर्षीयात् अष्टादश वयोवर्गीयेभ्यः बालकेभ्यः कोरोना प्रतिरोधी सूच्यौषधं शीघ्रमेव प्रदास्यते। एतत्कृते कोवैक्सीन इति सूच्यौषधस्य द्वितीय तृतीय चरणात्मकाय परीक्षणाय अनुमति स्वीकृता। केन्द्रीय औषध मानक नियंत्रण संघटनस्य विशेषज्ञ समित्याः एतेभ्यः परीक्षणेभ्यः अनुमति निस्सारिता। भारतस्य औषधि महानियंत्रकेन विषय विशेषज्ञ समित्याः परामर्शाः स्वीकृताः। एतानि परीक्षणानि पञ्चविंशत्युत्तर पञ्चशतं स्वस्थ स्वयंसेवकेषु करिष्यन्ते। परीक्षणापधौ स्वयंसेवकेभ्यः उभे सूच्यौषधे प्रदास्यते। उभयोः मध्ये अष्टाविंशति दिवसानाम् अन्तरालो भविष्यति। भारत बायोटेकेन भारतीय चिकित्सा अनुसंधान परिषदः साहाय्येन एतत् निर्मितं वर्तते। केन्द्रीय मन्त्रिमण्डलेन एडवांस केमिस्ट्री सेल बैटरी स्टोरेज इति वैद्युतिक प्रोत्साहन आधारित योजनायाः कृते अनुमतिः प्रदत्ता। मन्त्रिमण्डलेन वैद्युतिक भण्डारस्य कृते 18,100,000,000,000,000 राशिः स्वीकृता। एतत् मितात्मक परिव्ययेन उत्पादनाधारित प्रोत्साहन योजना अनुमता। विगते दिने नवदिल्ल्यां मन्त्रिमण्डलीयोपवेशनानन्तरं सूचना प्रसारण मन्त्रिणा प्रकाश जावडेकरेण वार्ताहराः संसूचिताः यत् एतस्य उद्देश्यं एसीसी 50 गीगावाटापूर्तिः एवमेव निर्माणक्षता ग्रहणं वर्तते। श्रीजावडेकरेण विज्ञापितं यत् अनया योजनया वाहनेभ्यः अतीव लाभो प्राप्यते। विद्युच्चालित गतिशीलता च संवर्धता भविष्यति। तेन प्रतिपादितं यत् वर्तमान समये भारतं 20,000,000,000,000,000 विद्युत संग्रहण यंत्रोपकरणानां आयातं करोति। अनया योजनया देशः आत्मनिर्भर भारत दिशि अग्रेसरो भविष्यति। भारते सूच्यौषधाभियानम् अभिलक्ष्य राष्ट्रिय प्रविधि परामर्श समूहेन NPAGI इत्यनेन भारतीय सिरम संस्थानस्य कोविड सूच्यौषधस्य कोविशील्ड इत्यस्य द्वयोः सूच्यौषधयोः मध्ये अन्तरालावधि 12 सप्ताहात् 16 सप्ताहपर्यन्तं करणार्थं परामर्शः प्रकटितः। साम्प्रतं एषा अन्तरालावधि 4 सप्ताहात् 6 सप्ताहपर्यन्तं वर्तते। NPAGI इति समूहेन कोविडतः स्वस्थीभूतानां कृते सूच्यौषधग्रहणावधि 6 मासान्तरं भवेत् इति परामृष्टः। समूह परामर्शानुगुणं गर्भवत्यः महिलाः अपि कोविड सूच्यौषधं ग्रहीतुं शक्नुवन्ति। एवञ्च एते परामर्शाः साम्प्रतं कोविड सूच्यौषध प्रबन्धनाय राष्ट्रिय विशेष समूहं प्रति प्रेष्यन्ते। दिल्ल्याः चिकित्सालयेषु कोविड संक्रमण प्रकरणेषु नैयून्यं समभिलक्ष्य प्राणवायु आवश्यकतायामपि न्यूनता समागता। दिल्ली प्रशासनस्य उपमुख्यमन्त्रिणा मनीष सिसोदिया वर्येण अद्य प्रतिपादितं यत् कोविड संक्रमण प्रकरणेषु नैयून्यानन्तरं प्राणवायु आवश्यकता अपि न्यूनता समागता। वार्ताहरान् सम्बोधयन् मनीष सिसोदिया प्रोक्तवान् यत् कोविड संवर्धित प्रकरणानि अभिलक्ष्य दिल्ल्यां प्राणवायु आवश्यकता अपि 700 मीट्रिक टन मितात्मिका एव। एतदर्थम् अवशिष्टा प्राणवायुः अन्येभ्यः राज्येभ्यः प्रदद्यात्। मनीष सिसोदिया वर्येण कोविड महामारीं विरुध्य प्रवर्तिते संघर्षे सहयोपलब्धीकरणार्थं केन्द्र प्रशासनं प्रति आभारो प्रकटितः। संघलोक सेवायोगस्य जून मासे 27 दिनांके प्रस्ताविता सिविल प्रारंभिक सेवा परीक्षा स्थगिता जाता। कोरोना महामार्याः वर्तमान विभीषिकां निध्याय निर्णयः एषः गृहीतः। परीक्षेयं सम्प्रति अक्टूबर मासे 10 दिनांके समायोजयिष्यते। असम प्रदेशे कोविड महामारीं निध्याय नागर क्षेत्रेषु समीपवर्ति क्षेत्रेषु च अद्य प्रभृति नूतनाः दिङ्निर्देशाः प्रसारिताः।